नमस्कार, एखन अपने लोकनिके स्वागत कर रहल छी कपिलेश्वर स्थानसँ। और कपिलेश्वर मिथिलाके लेल निश्चित रूपसँ मिथिलाके वैद्यनाथ कपिलेश्वर होथि या फेर कुशेश्वर होथि, हिनका वैद्यनाथके जे छै से हमरा सब उपाधि दै छियनि, मानल जाइ छथि। हमहूँ सब जलबोझी करी बाबाके दरबारमे अगर एलहुँ हेँ तऽ हमरा सब एहिठामसँ जल लऽ कऽ फेर मन्दिर तकके दूरी हमरा सब पार करब। हमरा सब आबि गेल छी बाबाके मन्दिरमे, हमसब प्रवेश कऽ रहल छी आओर हमरा सङ्गे पण्डित गंगेश्वर झा एखन हमरा सङ्गे छथि आओर हिनका सङ्गे हमसब मन्दिरमे चलब। ताहिके बाद जे छै से बाबाके महिमा आओर ओहिके बाद हमरा सब कोशिश करब जे हमसब कनेक रुद्राभिषेक करी। ओम ध्याये नित्यं महेशं रजतगिरणुहं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमिगुबराभीतिहस्तं प्रसन्नं पद्मासीनं समन्तास्तुतिममरगणैर्व्याघ्रकृत्तिं वसानं विश्वाद्यं विश्ववन्द्यं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रम्। ॐ नमः सम्भवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ यस्याङ्के च विभाति भूधरसुता देवापगामस्तके बाले बालविदुर्गलेश गरलं यस्योर्शिव्यालराट् सोऽयं भूति विभूषणः सुरवरः सर्वाधिपः सर्वदा सर्व सर्वगतः शिवः शशिनिवः श्रीशङ्करः पातु माम्। एक ध्यान पुष्पं श्री कपिलेश्वर शाम्ब सदा शिवाय नमः। हरिः ॐ भूर्भुवः स्वः। ॐ नमस्ते रुद्रमन्यभूतोतैघवे नमः। बाहुभ्यां तदे नमः। जाते ऋषिवातनोर्घोरा पापकासनी तयान सन्वासन्त मया गिरिसन्ताभिजाकसीः जामि खुङ्गिरि सन्तास्ते बिभर्कस्तवे शिवाङ्गिरि ततं कुरुं माहि गुंसेः परखञ्जगतः शिवेन वत्सात्वा गिरिसाक्षा वदामसि यथा नः सर्वमिजगदक्ष्मगुं सुमनासता। अद्य तद्वक्ता प्रथमो दैव्योऽभिककञ्च सर्वाञ्च भयन्त सर्वात् जातु धान्यो धराचीः पराशुभ असौजस्ताम्रो अरुणौ तव भ्रूः सुमङ्गलः जे चैन गुं रुद्राभितो दिक्षुषिताः शास्त्रसौ वैखा गुं हरैमहे असौजो वसर्पति नीलगिरिवो विलोहिता उतैनङ्गोपादृसन्नल सन्नुदार्ज षष्ठो मृडयातिनः। नमस्तु नीलगिरिवाय शास्त्राक्षाय मीडुखे अथो जसो सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्मनसमुभयोरातर्क्णोर्जाम्म जास्तत्यास्तैखवाः पराता भगव बप विजन्धनुः कपर्दिनो विशल्यो बाणबान्नुतने सन्नस जायिखवावृषण खङ्गदीः जाते तिर्मढुष्मास्ते बभूवते धनुः तयास्मानि विश्वतस्मया परिभुजा परिते धन्मनो हेतिरस्मान् विनक्तु विश्वता अथ जयखुद स्वारे अस्मान् निधेहि तम् अब तद्धनुषगुं सहस्राक्ष खुदे निषिद्ध शल्यानां मुखा शिवो न सुमना भव। नमस्तायुधायाना तथाय धृष्णवे उभाभ्यां तते नमो बाहुभ्यां तव धन्मने मानो महान्तु मुतमानो अर्भकं मानो जन्तु मुतमानुक्षितं मानोपतिः पितरं मोत मातृमान्ना प्रियास्तन्वो रुद्रिरेखा मानस्तोके तनये मान आयुखे मानो गोखु मानो स्वेघुरिरेखा मानो वीरान् रुद्रभामिनो बधिरभिमन्तः सदमित्वा हवामहे। श्री कपिलेश्वर साम्ब सदा शिवाय नमः। ओम उनरलिके उंगई उछाय टलरण मगणनम जब घर तक जब घर तक खाफा चट चट सब कबै सक्षर हल। श्री कपिलेश्वर साम्ब सदा सदा शिवाय नमः। त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनं गुरुर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। श्रीवर्चस्वम् आयुष्यम् आविधात्वं मानं महीयते धनं धान्यं पशुं बहुपुत्रलाभं सत्संवत्सरं दीर्घमायुः। ॐ स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति न तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। आदित्या वसवो रुद्रा विश्वे देवा सपितृका तिलकं ते प्रयच्छन्तु सर्वकामार्थसिद्धये। तऽ अपने सब देखलहुँ हमरा सब रुद्राभिषेक प्रायः सम्पन्न केलहुँ।